इन्द्र उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नाढ्यै नमो नमः। सम्पद्धिष्ठातृदेव्यै महादेव्यै नमो नमः। शस्याधिष्ठातृदेव्यै च शस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे च महालक्ष्मी लक्ष्मी क्षीरोदसागरे। स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मी नृपालये। गृहलक्ष्मीश्च गृहीणां गेहे च गृहदेवता। सुरभिषा गवां माता दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दानी कव्यदानी स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाष्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तनधयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्यक्तस्तनो मातृहीना स चेज्जीवति देवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिगस्तं च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि। कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं। सर्वाधिकारमेवं वै प्रभावां च प्रतापकं। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रश्च सर्वः सुरगणैः ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा
पुष्पमाला मनोहरां केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि ययोर्देवाश्च सन्तुष्टास् स्वं स्वं स्थानं च नारद देवी ययो हरे कोडं हृष्टा क्षीरोदशायिनः ययतुस्त्वौ स्वस्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशीषं तौ च देवेभ्यः प्रतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपैर्नैव स्तोत्रसिद्धिर्भवेन्नृणाम् सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरे भक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नाढ्यै नमो नमः सम्पद्धिष्ठातृदेव्यै महादेव्यै नमो नमः शस्याधिष्ठातृदेव्यै च शस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे च महालक्ष्मी लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मी निर्पालये गृहलक्ष्मीश्च गृहीणां गेहे च गृहदेवता शुरभीषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाष्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनधयानां त्वं माता शिशूनां शैशवे यथा तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीना स चेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिगस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि
बलं देहि सुरेश्वरि, कीर्तिं देहि धनं देहि, पुत्रान् मह्यं च देहि वै। कामं देहि मतिं देहि, भोगान् देहि हरिप्रिये, ज्ञानं देहि च धर्मं च, सर्वसौभाग्यमीप्सितं। सर्वाधिकारमेवं वै प्रभावां च प्रतापकं, जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः, सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमाला मनोहरां, केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि। ययोर्देवाश्च सन्तुष्टास् स्वं स्वं स्थानं च नारद, देवी ययो हरे कोडं हृष्टा क्षीरोदशायिनः। ययतुस्त्वौ स्वस्वगृहं ब्रह्मेशानौ च नारद, दत्त्वा शुभाशीषं तौ च देवेभ्यः प्रतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः, कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः, पञ्चलक्षजपैर्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः, महासुखी च राजेन्द्रो भविष्यति न संशयः। इति ब्रह्मवैवर्तमहापुराणे द्वितीयप्रकृतिखण्डे नारदनारायणसंवादे 39तमोऽध्याये महेन्द्रकृत श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णम्।